Namaste devotees. Tuesday is known as Mangalvar. Mangalvar is the day to worship Goddess Mother Durga. Mangal means auspicious. Since Goddess Mother Durga gives auspicious results, she is worshipped on Tuesdays or Mangalvars. On every Tuesday, by listening to this mantra, protection from all types of problems and negative energies will be obtained. Success will be obtained. Darkness of life will be destroyed and spiritual knowledge will be obtained. This is an ancient Durga mantra. This mantra is taken from Rig Veda. The name of this mantra is Shri Durga Sukta Mantra. Sukta means well said or mantra said correctly. Now, let's listen to this ancient Durga Sukta mantra with devotion. Before listening to the mantra, comment as Jai Mata Di, and if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः स
स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः।
स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः।
स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः।
स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममराति यतो विदहाति वेदः।
स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः। ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः। स
स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः ॐ जातवेदसः सुनवाम सोममरातीयतो विदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः